ॐ श्री कुलदेवताभ्यो नमः। प्रिय भक्तों, जब भी कुल पर घोर संकट मंडराए या कुल दोष हो, पितृ दोष हो, वास्तु दोष हो या कोई भी ग्रह पीड़ा आपका साथ ना छोड़े, कोई भी कार्य आप यदि करते हैं और आपको सफलता प्राप्त नहीं हो रही है और सफल होने का कोई रास्ता भी यदि आपको नहीं दिखलाई दे रहा है, तब आप कुल देवताओं के इन 108 नामों को नित्य श्रवण करना प्रारंभ कर दें। यह आपका अटूट सहारा बन सकते हैं। यह नाम केवल नाम ही नहीं बल्कि दिव्य शक्ति का आवाहन है। तो आइए भाव भक्ति के साथ में श्री कुल देवता के इन पावन 108 नामों को श्रवण करते हैं। ॐ श्री कुलनाथाय नमः। ॐ वंशपालकाय नमः। ॐ धर्म संस्थापकाय नमः। ॐ संकटनाशकाय नमः। ॐ कार्यसिद्धिदायकाय नमः। ॐ समृद्धिप्रदायकाय नमः। ॐ ऋणमुक्तिदायकाय नमः। ॐ पितृदोषनिवारकाय नमः। ॐ ग्रामरक्षकाय नमः। ॐ कुलशुद्धिदायकाय नमः। ॐ गुप्तरक्षकाय नमः। ॐ वंशवर्धकाय नमः। ॐ रक्षाकवचधारिणे नमः। ॐ चतुर्वेदीरक्षकाय नमः। ॐ भूमिपालकाय नमः। ॐ धर्मध्वजाय नमः। ॐ दिव्यतेजसे नमः। ॐ धर्मराजाय नमः। ॐ सत्यधर्माय नमः। ॐ योगिश्रेष्ठाय नमः। ॐ शक्तिप्रदायकाय नमः। ॐ सर्वविघ्नहर्त्रे नमः। ॐ मनःशान्तिकराय नमः। ॐ कुलपूज्याय नमः। ॐ अग्निरूपाय नमः। ॐ भैरवरूपाय नमः। ॐ नृसिंहरूपाय नमः। ॐ विष्णुरूपाय नमः। ॐ ग्रामदेवताय नमः। ॐ धर्मदायाय नमः। ॐ सर्वरक्षकाय नमः। ॐ ग्रहक्लेशहर्त्रे नमः। ॐ व्यापारसिद्धिदायकाय नमः। ॐ धनप्रदायकाय नमः। ॐ विजयप्रदायकाय नमः। ॐ कुलगौरववर्धकाय नमः। ॐ वन्दनमुक्तिदायकाय नमः। ॐ अचल विभूतये नमः। ॐ मनोकामनापूरकाय नमः। ॐ कष्टनिवारकाय नमः। ॐ शत्रुनाशकाय नमः। ॐ बलवर्धकाय नमः। ॐ आयुवर्धकाय नमः। ॐ आरोग्यदायकाय नमः। ॐ ध्यानप्रदायकाय नमः। ॐ वंशसंरक्षकाय नमः। ॐ सर्वकामफलप्रदायकाय नमः। ॐ कुलभद्राय नमः। ॐ लोकपूज्याय नमः। ॐ सनातनाय नमः। ॐ महाशक्तिमये नमः। ॐ एकवीराय नमः। ॐ कुलरक्षकाय नमः। ॐ तेजस्विने नमः। ॐ मृत्युञ्जयाय नमः। ॐ देवाधिदेवाय नमः। ॐ कालभैरवाय नमः। ॐ रक्षाधिपाय नमः। ॐ वज्रपाणये नमः। ॐ भवसागरतारकाय नमः। ॐ श्रीनारायणाय नमः। ॐ दिक्पालाय नमः। ॐ भूधराय नमः। ॐ कुलकल्पाय नमः। ॐ पुण्यसञ्चायकाय नमः। ॐ अन्नप्रदायकाय नमः। ॐ श्वासप्रदायकाय नमः। ॐ उग्रतेजसे नमः। ॐ धन्याय नमः। ॐ कल्याणदायकाय नमः। ॐ बहुजनहिताय नमः। ॐ कृपालवाय नमः। ॐ स्नेहमयाय नमः। ॐ ब्रह्मरूपिणे नमः। ॐ सर्वज्ञाय नमः। ॐ दुष्टदमनाय नमः। ॐ स्वर्गदायकाय नमः। ॐ तपस्विने नमः। ॐ महात्मने नमः। ॐ सत्यप्रतिष्ठाय नमः। ॐ कुलदोषविनाशकाय नमः। ॐ कुलसमृद्धिकराय नमः। ॐ कलहशमनाय नमः। ॐ सौभाग्यदायकाय नमः। ॐ वरप्रदायकाय नमः। ॐ सन्तानदायकाय नमः। ॐ कुलचिन्ताशमनाय नमः। ॐ गुप्तकृपाकराय नमः। ॐ तीव्रप्रसन्नाय नमः। ॐ सर्वयोगप्रदायकाय नमः। ॐ चतुर्भुजाय नमः। ॐ धर्मवृद्धिकराय नमः। ॐ विवाहसिद्धिप्रदायकाय नमः। ॐ सत्यव्रताय नमः। ॐ धर्मनिष्ठाय नमः। ॐ कुलानन्दप्रदायकाय नमः। ॐ कुलचिन्तानिवारकाय नमः। ॐ कुलशान्तिकराय नमः। ॐ पितृपूज्याय नमः। ॐ वंशपावनाय नमः। ॐ गोपनीयाय नमः। ॐ मूलाधारस्थिताय नमः। ॐ सर्वमङ्गलप्रदायकाय नमः। ॐ कुलरक्षाकारिणे नमः। ॐ भक्तवत्सलाय नमः। ॐ सकलशुभप्रदायकाय नमः। ॐ स्वाभाविकदायकाय नमः। ॐ श्रीकुलदेवताय नमः। ॐ श्रीकुलनाथाय नमः। ॐ वंशपालकाय नमः। ॐ धर्मसंस्थापकाय नमः। ॐ संकटनाशकाय नमः। ॐ कार्यसिद्धिदायकाय नमः। ॐ समृद्धिप्रदायकाय नमः। ॐ ऋणमुक्तिदायकाय नमः। ॐ पितृदोषनिवारकाय नमः। ॐ ग्रामरक्षकाय नमः। ॐ कुलशुद्धिदायकाय नमः। ॐ गुप्तरक्षकाय नमः। ॐ वंशवर्धकाय नमः। ॐ रक्षाकवचधारिणे नमः। ॐ चतुर्वेदीरक्षकाय नमः। ॐ भूमिपालकाय नमः। ॐ धर्मध्वजाय नमः। ॐ दिव्यतेजसे नमः। ॐ धर्मराजाय नमः। ॐ सत्यधर्माय नमः। ॐ योगिश्रेष्ठाय नमः। ॐ शक्तिप्रदायकाय नमः। ॐ सर्वविघ्नहर्त्रे नमः। ॐ मनःशान्तिकराय नमः। ॐ कुलपूज्याय नमः। ॐ अग्निरूपाय नमः। ॐ भैरवरूपाय नमः। ॐ नृसिंहरूपाय नमः। ॐ विष्णुरूपाय नमः। ॐ ग्रामदेवताय नमः। ॐ धर्मदायाय नमः। ॐ सर्वरक्षकाय नमः। ॐ ग्रहक्लेशहर्त्रे नमः। ॐ व्यापारसिद्धिदायकाय नमः। ॐ धनप्रदायकाय नमः। ॐ विजयप्रदायकाय नमः। ॐ कुलगौरववर्धकाय नमः। ॐ वन्दनमुक्तिदायकाय नमः। ॐ अचलविभूतये नमः। ॐ मनोकामनापूरकाय नमः। ॐ कष्टनिवारकाय नमः। ॐ शत्रुनाशकाय नमः। ॐ बलवर्धकाय नमः। ॐ आयुवर्धकाय नमः। ॐ आरोग्यदायकाय नमः। ॐ ध्यानप्रदायकाय नमः। ॐ वंशसंरक्षकाय नमः। ॐ सर्वकामफलप्रदायकाय नमः। ॐ कुलभद्राय नमः। ॐ लोकपूज्याय नमः। ॐ सनातनाय नमः। ॐ महाशक्तिमये नमः। ॐ एकवीराय नमः। ॐ कुलरक्षकाय नमः। ॐ तेजस्विने नमः। ॐ मृत्युञ्जयाय नमः। ॐ देवाधिदेवाय नमः। ॐ कालभैरवाय नमः। ॐ रक्षाधिपाय नमः। ॐ वज्रपाणये नमः। ॐ भवसागरतारकाय नमः। ॐ श्रीनारायणाय नमः। ॐ दिक्पालाय नमः। ॐ भूधराय नमः। ॐ कुलकल्पाय नमः। ॐ पुण्यसञ्चायकाय नमः। ॐ अन्नप्रदायकाय नमः। ॐ श्वासप्रदायकाय नमः। ॐ उग्रतेजसे नमः। ॐ धन्याय नमः। ॐ कल्याणदायकाय नमः। ॐ बहुजनहिताय नमः। ॐ कृपालवाय नमः। ॐ स्नेहमयाय नमः। ॐ ब्रह्मरूपिणे नमः। ॐ सर्वज्ञाय नमः। ॐ दुष्टदमनाय नमः। ॐ स्वर्गदायकाय नमः। ॐ तपस्विने नमः। ॐ महात्मने नमः। ॐ सत्यप्रतिष्ठाय नमः। ॐ कुलदोषविनाशकाय नमः। ॐ कुलसमृद्धिकराय नमः। ॐ कलहशमनाय नमः। ॐ सौभाग्यदायकाय नमः। ॐ वरप्रदायकाय नमः। ॐ सन्तानदायकाय नमः। ॐ कुलचिन्ताशमनाय नमः। ॐ गुप्तकृपाकराय नमः। ॐ तीव्रप्रसन्नाय नमः। ॐ सर्वयोगप्रदायकाय नमः। ॐ चतुर्भुजाय नमः। ॐ धर्मवृद्धिकराय नमः। ॐ विवाहसिद्धिप्रदायकाय नमः। ॐ सत्यव्रताय नमः। ॐ धर्मनिष्ठाय नमः। ॐ कुलानन्दप्रदायकाय नमः। ॐ कुलचिन्तानिवारकाय नमः। ॐ कुलशान्तिकराय नमः। ॐ पितृपूज्याय नमः। ॐ वंशपावनाय नमः। ॐ गोपनीयाय नमः। ॐ मूलाधारस्थिताय नमः। ॐ सर्वमङ्गलप्रदायकाय नमः। ॐ कुलरक्षाकारिणे नमः। ॐ भक्तवत्सलाय नमः। ॐ सकलशुभप्रदायकाय नमः। ॐ स्वाभाविकदायकाय नमः। ॐ श्रीकुलदेवताय नमः। ॐ श्रीकुलनाथाय नमः। ॐ वंशपालकाय नमः। ॐ धर्मसंस्थापकाय नमः। ॐ संकटनाशकाय नमः। ॐ कार्यसिद्धिदायकाय नमः। ॐ समृद्धिप्रदायकाय नमः। ॐ ऋणमुक्तिदायकाय नमः। ॐ पितृदोषनिवारकाय नमः। ॐ ग्रामरक्षकाय नमः। ॐ कुलशुद्धिदायकाय नमः। ॐ गुप्तरक्षकाय नमः। ॐ वंशवर्धकाय नमः। ॐ रक्षाकवचधारिणे नमः। ॐ चतुर्वेदीरक्षकाय नमः। ॐ भूमिपालकाय नमः। ॐ धर्मध्वजाय नमः। ॐ दिव्यतेजसे नमः। ॐ धर्मराजाय नमः। ॐ सत्यधर्माय नमः। ॐ योगिश्रेष्ठाय नमः। ॐ शक्तिप्रदायकाय नमः। ॐ सर्वविघ्नहर्त्रे नमः। ॐ मनःशान्तिकराय नमः। ॐ कुलपूज्याय नमः। ॐ अग्निरूपाय नमः। ॐ भैरवरूपाय नमः। ॐ नृसिंहरूपाय नमः। ॐ विष्णुरूपाय नमः। ॐ ग्रामदेवताय नमः। ॐ धर्मदायाय नमः। ॐ सर्वरक्षकाय नमः। ॐ ग्रहक्लेशहर्त्रे नमः। ॐ व्यापारसिद्धिदायकाय नमः। ॐ धनप्रदायकाय नमः। ॐ विजयप्रदायकाय नमः। ॐ कुलगौरववर्धकाय नमः। ॐ वन्दनमुक्तिदायकाय नमः। ॐ अचलविभूतये नमः। ॐ मनोकामनापूरकाय नमः। ॐ कष्टनिवारकाय नमः। ॐ शत्रुनाशकाय नमः। ॐ बलवर्धकाय नमः। ॐ आयुवर्धकाय नमः। ॐ आरोग्यदायकाय नमः। ॐ ध्यानप्रदायकाय नमः। ॐ वंश संरक्षकाय नमः। ॐ सर्वकामफलप्रदायकाय नमः। ॐ कुलभद्राय नमः। ॐ लोकपूज्याय नमः। ॐ सनातनाय नमः। ॐ महाशक्तिमये नमः। ॐ एकवीराय नमः। ॐ कुलरक्षकाय नमः। ॐ तेजस्विने नमः। ॐ मृत्युञ्जयाय नमः। ॐ देवाधिदेवाय नमः। ॐ कालभैरवाय नमः। ॐ रक्षाधिपाय नमः। ॐ वज्रपाणये नमः। ॐ भवसागरतारकाय नमः। ॐ श्रीनारायणाय नमः। ॐ दिक्पालाय नमः। ॐ भूधराय नमः। ॐ कुलकल्पाय नमः। ॐ पुण्यसञ्चायकाय नमः। ॐ अन्नप्रदायकाय नमः। ॐ श्वासप्रदायकाय नमः। ॐ उग्रतेजसे नमः। ॐ धन्याय नमः। ॐ कल्याणदायकाय नमः। ॐ बहुजनहिताय नमः। ॐ कृपालवाय नमः। ॐ स्नेहमयाय नमः। ॐ ब्रह्मरूपिणे नमः। ॐ सर्वज्ञाय नमः। ॐ दुष्टदमनाय नमः। ॐ स्वर्गदायकाय नमः। ॐ तपस्विने नमः। ॐ महात्मने नमः। ॐ सत्यप्रतिष्ठाय नमः। ॐ कुलदोषविनाशकाय नमः। ॐ कुलसमृद्धिकराय नमः। ॐ कलहशमनाय नमः। ॐ सौभाग्यदायकाय नमः। ॐ वरप्रदायकाय नमः। ॐ सन्तानदायकाय नमः। ॐ कुलचिन्ताशमनाय नमः। ॐ गुप्तकृपाकराय नमः। ॐ तीव्रप्रसन्नाय नमः। ॐ सर्वयोगप्रदायकाय नमः। ॐ चतुर्भुजाय नमः। ॐ धर्मवृद्धिकराय नमः। ॐ विवाहसिद्धिप्रदायकाय नमः। ॐ सत्यव्रताय नमः। ॐ धर्मनिष्ठाय नमः। ॐ कुलानन्दप्रदायकाय नमः। ॐ कुलचिन्तानिवारकाय नमः। ॐ कुलशान्तिकराय नमः। ॐ पितृपूज्याय नमः। ॐ वंशपावनाय नमः। ॐ गोपनीयाय नमः। ॐ मूलाधारस्थिताय नमः। ॐ सर्वमङ्गलप्रदायकाय नमः। ॐ कुलरक्षाकारिणे नमः। ॐ भक्तवत्सलाय नमः। ॐ सकलशुभप्रदायकाय नमः। ॐ स्वाभाविकदायकाय नमः। ॐ श्रीकुलदेवताय नमः। ॐ श्रीकुलनाथाय नमः। ॐ वंशपालकाय नमः। ॐ धर्मसंस्थापकाय नमः। ॐ संकटनाशकाय नमः। ॐ कार्यसिद्धिदायकाय नमः। ॐ समृद्धिप्रदायकाय नमः। ॐ ऋणमुक्तिदायकाय नमः। ॐ पितृदोषनिवारकाय नमः। ॐ ग्रामरक्षकाय नमः। ॐ कुलशुद्धिदायकाय नमः। ॐ गुप्तरक्षकाय नमः। ॐ वंशवर्धकाय नमः। ॐ रक्षाकवचधारिणे नमः। ॐ चतुर्वेदीरक्षकाय नमः। ॐ भूमिपालकाय नमः। ॐ धर्मध्वजाय नमः। ॐ दिव्यतेजसे नमः। ॐ धर्मराजाय नमः। ॐ सत्यधर्माय नमः। ॐ योगिश्रेष्ठाय नमः। ॐ शक्तिप्रदायकाय नमः। ॐ सर्वविघ्नहर्त्रे नमः। ॐ मनःशान्तिकराय नमः। ॐ कुलपूज्याय नमः। ॐ अग्निरूपाय नमः। ॐ भैरवरूपाय नमः। ॐ नृसिंहरूपाय नमः। ॐ विष्णुरूपाय नमः। ॐ ग्रामदेवताय नमः। ॐ धर्मदायाय नमः। ॐ सर्वरक्षकाय नमः। ॐ ग्रहक्लेशहर्त्रे नमः। ॐ व्यापारसिद्धिदायकाय नमः। ॐ धनप्रदायकाय नमः। ॐ विजयप्रदायकाय नमः। ॐ कुलगौरववर्धकाय नमः। ॐ वन्दनमुक्तिदायकाय नमः। ॐ अचल विभूतये नमः। ॐ मनोकामनापूरकाय नमः। ॐ कष्टनिवारकाय नमः। ॐ शत्रुनाशकाय नमः। ॐ बलवर्धकाय नमः। ॐ आयुवर्धकाय नमः। ॐ आरोग्यदायकाय नमः। ॐ ध्यानप्रदायकाय नमः। ॐ वंशसंरक्षकाय नमः। ॐ सर्वकामफलप्रदायकाय नमः। ॐ कुलभद्राय नमः। ॐ लोकपूज्याय नमः। ॐ सनातनाय नमः। ॐ महाशक्तिमये नमः। ॐ एकवीराय नमः। ॐ कुलरक्षकाय नमः। ॐ तेजस्विने नमः। ॐ मृत्युञ्जयाय नमः। ॐ देवाधिदेवाय नमः। ॐ कालभैरवाय नमः। ॐ रक्षाधिपाय नमः। ॐ वज्रपाणये नमः। ॐ भवसागरतारकाय नमः। ॐ श्रीनारायणाय नमः। ॐ दिक्पालाय नमः। ॐ भूधराय नमः। ॐ कुलकल्पाय नमः। ॐ पुण्यसञ्चायकाय नमः। ॐ अन्नप्रदायकाय नमः। ॐ श्वासप्रदायकाय नमः। ॐ उग्रतेजसे नमः। ॐ धन्याय नमः। ॐ कल्याणदायकाय नमः। ॐ बहुजनहिताय नमः। ॐ कृपालवाय नमः। ॐ स्नेहमयाय नमः। ॐ ब्रह्मरूपिणे नमः। ॐ सर्वज्ञाय नमः। ॐ दुष्टदमनाय नमः। ॐ स्वर्गदायकाय नमः। ॐ तपस्विने नमः। ॐ महात्मने नमः। ॐ सत्यप्रतिष्ठाय नमः। ॐ कुलदोषविनाशकाय नमः। ॐ कुलसमृद्धिकराय नमः। ॐ कलहशमनाय नमः। ॐ सौभाग्यदायकाय नमः। ॐ वरप्रदायकाय नमः। ॐ सन्तानदायकाय नमः। ॐ कुलचिन्ताशमनाय नमः। ॐ गुप्तकृपाकराय नमः। ॐ तीव्रप्रसन्नाय नमः। ॐ सर्वयोगप्रदायकाय नमः। ॐ चतुर्भुजाय नमः। ॐ धर्मवृद्धिकराय नमः। ॐ विवाहसिद्धिप्रदायकाय नमः। ॐ सत्यव्रताय नमः। ॐ धर्मनिष्ठाय नमः। ॐ कुलानन्दप्रदायकाय नमः। ॐ कुलचिन्तानिवारकाय नमः। ॐ कुलशान्तिकराय नमः। ॐ पितृपूज्याय नमः। ॐ वंशपावनाय नमः। ॐ गोपनीयाय नमः। ॐ मूलाधारस्थिताय नमः। ॐ सर्वमङ्गलप्रदायकाय नमः। ॐ कुलरक्षाकारिणे नमः। ॐ भक्तवत्सलाय नमः। ॐ सकलशुभप्रदायकाय नमः। ॐ स्वाभाविकदायकाय नमः। ॐ श्रीकुलदेवताय नमः। ॐ श्रीकुलनाथाय नमः। ॐ वंशपालकाय नमः। ॐ धर्मसंस्थापकाय नमः। ॐ संकटनाशकाय नमः। ॐ कार्यसिद्धिदायकाय नमः। ॐ समृद्धिप्रदायकाय नमः। ॐ ऋणमुक्तिदायकाय नमः। ॐ पितृदोषनिवारकाय नमः। ॐ ग्रामरक्षकाय नमः। ॐ कुलशुद्धिदायकाय नमः। ॐ गुप्तरक्षकाय नमः। ॐ वंशवर्धकाय नमः। ॐ रक्षाकवचधारिणे नमः। ॐ चतुर्वेदीरक्षकाय नमः। ॐ भूमिपालकाय नमः। ॐ धर्मध्वजाय नमः। ॐ दिव्यतेजसे नमः। ॐ धर्मराजाय नमः। ॐ सत्यधर्माय नमः। ॐ योगिश्रेष्ठाय नमः। ॐ शक्तिप्रदायकाय नमः। ॐ सर्वविघ्नहर्त्रे नमः। ॐ मनःशान्तिकराय नमः। ॐ कुलपूज्याय नमः। ॐ अग्निरूपाय नमः। ॐ भैरवरूपाय नमः। ॐ नृसिंहरूपाय नमः। ॐ विष्णुरूपाय नमः। ॐ ग्रामदेवताय नमः। ॐ धर्मदायाय नमः। ॐ सर्वरक्षकाय नमः। ॐ ग्रहक्लेशहर्त्रे नमः। ॐ व्यापारसिद्धिदायकाय नमः। ॐ धनप्रदायकाय नमः। ॐ विजयप्रदायकाय नमः। ॐ कुलगौरववर्धकाय नमः। ॐ वन्दनमुक्तिदायकाय नमः। ॐ अचलविभूतये नमः। ॐ मनोकामनापूरकाय नमः। ॐ कष्टनिवारकाय नमः। ॐ शत्रुनाशकाय नमः। ॐ बलवर्धकाय नमः। ॐ आयुवर्धकाय नमः। ॐ आरोग्यदायकाय नमः। ॐ ध्यानप्रदायकाय नमः। ॐ वंशसंरक्षकाय नमः। ॐ सर्वकामफलप्रदायकाय नमः। ॐ कुलभद्राय नमः। ॐ लोकपूज्याय नमः। ॐ सनातनाय नमः। ॐ महाशक्तिमये नमः। ॐ एकवीराय नमः। ॐ कुलरक्षकाय नमः। ॐ तेजस्विने नमः। ॐ मृत्युञ्जयाय नमः। ॐ देवाधिदेवाय नमः। ॐ कालभैरवाय नमः। ॐ रक्षाधिपाय नमः। ॐ वज्रपाणये नमः। ॐ भवसागरतारकाय नमः। ॐ श्रीनारायणाय नमः। ॐ दिक्पालाय नमः। ॐ भूधराय नमः। ॐ कुलकल्पाय नमः। ॐ पुण्यसञ्चायकाय नमः। ॐ अन्नप्रदायकाय नमः। ॐ श्वासप्रदायकाय नमः। ॐ उग्रतेजसे नमः। ॐ धन्याय नमः। ॐ कल्याणदायकाय नमः। ॐ बहुजनहिताय नमः। ॐ कृपालवाय नमः। ॐ स्नेहमयाय नमः। ॐ ब्रह्मरूपिणे नमः। ॐ सर्वज्ञाय नमः। ॐ दुष्टदमनाय नमः। ॐ स्वर्गदायकाय नमः। ॐ तपस्विने नमः। ॐ महात्मने नमः। ॐ सत्यप्रतिष्ठाय नमः। ॐ कुलदोषविनाशकाय नमः। ॐ कुलसमृद्धिकराय नमः। ॐ कलहशमनाय नमः। ॐ सौभाग्यदायकाय नमः। ॐ वरप्रदायकाय नमः। ॐ सन्तानदायकाय नमः। ॐ कुलचिन्ताशमनाय नमः। ॐ गुप्तकृपाकराय नमः। ॐ तीव्रप्रसन्नाय नमः। ॐ सर्वयोगप्रदायकाय नमः। ॐ चतुर्भुजाय नमः। ॐ धर्मवृद्धिकराय नमः। ॐ विवाहसिद्धिप्रदायकाय नमः। ॐ सत्यव्रताय नमः। ॐ धर्मनिष्ठाय नमः। ॐ कुलानन्दप्रदायकाय नमः। ॐ कुलचिन्तानिवारकाय नमः। ॐ कुलशान्तिकराय नमः। ॐ पितृपूज्याय नमः। ॐ वंशपावनाय नमः। ॐ गोपनीयाय नमः। ॐ मूलाधारस्थिताय नमः। ॐ सर्वमङ्गलप्रदायकाय नमः। ॐ कुलरक्षाकारिणे नमः। ॐ भक्तवत्सलाय नमः। ॐ सकलशुभप्रदायकाय नमः। ॐ स्वाभाविकदायकाय नमः। ॐ श्री कुलदेवताय नमः।